हरिः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनी। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादं प्रबोधिनीं श्रियं देवीमुपंह्रये श्रीर्मां देवीर्जुषतां। कां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्ती। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। मनस काममाकूतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्री श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनी। यस्यां हिरण्यं प्रभूतं गा। हमका चाही बदला। It's a Friendly match. दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचि प्रयतो भूत्वा जुहुयादजमन्वहम्। श्रियः पञ्चदशर्चर्च श्रीकामः सततै जपेत्। पद्मानने पद्म ऊरु पद्माक्षि पद्मसम्भवे। त्वं मां भजस्व पद्माक्षि येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने। धनं मे जुषतां देवी सर्वकामांश देहि मे। पुत्रपौत्रधनं धान्यं हस्तश्वादिगवेरथं। प्रजानां भवसि माता आयुष्मन्तं करोतु माम्। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः। धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु ते। वैनतेय सोमं पिबतु वृत्रः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युतः। रोहन्तु सर्वबीजान्यवब्रह्म द्विषो जहि। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी। विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी। गम्भीरावर्तनाभि स्तनभरनमिता शुभ्रवस्त्रोत्तरीया। लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः। नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनया श्रीरङ्गधामेश्वरी। दासीभूतसमस्तदेववनिता लोकैकदीपाङ्कुरां। श्रीमन्मन्दकटाक्षलब्धविभवा ब्रह्मेन्द्रगङ्गाधरां। त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती। श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशौ पाशं भीतिमुद्रां करैर्वहन्तीं कमलासनस्थां। बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। नारायणि नमोऽस्तु ते। नारायणि नमोऽस्तु ते। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे। भगवति हरिवल्लभे मनोज्ञे। त्रिभुवनभूतिकरी प्रसीद मह्यम्। विष्णुपत्नीं क्षमां देवीं माधवी माधवप्रिया। विष्णो प्रियसखीं देवीं नमाम्यच्युतवल्लभा। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीवर्चस्यमायुष्यमारोग्यमाविधात् पवमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। य एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। श्री गुरुभ्यो नमः। श्री गणेश शारदा गुरुभ्यो नमः। अथ श्री प्रार्थना पूर्वक नमस्कारं करोमि। ॐ गजाननं भूतगणाधिसेवितं कपित्थजम्भोफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर तव पादपङ्कजम्। सर्व सद्भक्तांना ओम नमः शिवाय, हरि ओम, ओम नमो भगवते वासुदेवाय। सर्व सद्भक्तांनी या अधिक मासामध्ये आपण जप, तप, पूजा, पाठ, दान, धर्म आपण केलेला आहात व रोज आपण घरामध्ये बसून नामस्मरण केलेलं आहात। या कोरोना महामारीमध्ये सर्व जग, सर्व विश्वच संकटामध्ये आहे आणि विशेष भारतामध्ये, विशेष म्हटल्यानंतर त्याच्यात महाराष्ट्रामध्ये अजून कुठलंही मंदिर उघडलेलं नाही आहे, तरीसुद्धा भक्तांनी घरात बसून देवाचं, कुलदेवताचं नामस्मरण करत आहेत। आता हा जो महायज्ञ आहे संध्याकाळच्या टायमाचा 5 ते 6 या दरम्यान सर्व भक्तगण असा आत्मा ह्याच्यानं बसलेला आहेत पूजाला की आम्हाला वाटतो की त्यांनी येथे समोरच आमच्या समोर हवनाला बसलेला आहेत असा आम्हाला वाटतो। आता या कोरोना महामारी विषाणू लवकरात लवकर संपुष्टात यावा म्हणून सर्व सद्भक्त, गुरुवर्य, शिवाचार्य, जगद्गुरु सर्व त्या त्या स्थानी त्यांनी राहून मंत्र, जप, तप, अनुष्ठान, होम, यज्ञ, याग करत आहेत। तरी सर्व सद्भक्तांनी आपला संसार आणि काम, उद्योग, व्यापार करून हा वेळात वेळ त्यांनी काढून हा कार्यक्रम बघू लागले आहेत। या कोरोना महामारीमध्ये एक चांगला आपल्याला वागणूक मिळाला आहे, म्हणजे की आपण सर्वत्र माता, पिता, बंधू, बळग, भगिनी यांनी सर्वजण कुटुंबसहित मिळून आपण या मोबाईलवर, या फेसबुकच्या माध्यमातून शिवमहिमा या पेजवर आपण लाईव्ह हा कार्यक्रम बघत आहात। खरंच तुम्ही पुण्यवान आहात, धन्य आहात। या पृथ्वीतलामध्ये जसा हा कोरोना विषाणूमुळं भय जे निर्माण झालेलं आहे, आपण सुरक्षित राहायचं आहे आणि घरी राहून जो होम हवनाचा कार्यक्रम करता हा खूप आनंददायी बातमी आहे। तरी सर्वजण आज मंगळवार आणि पंचमी तिथी आहे, कृष्ण पक्षातील पंचमी तिथी आहे। सर्व भक्तगणांना शुभाशीर्वाद देतो आणि आजचा हवनाचा कार्यास आम्ही प्रारंभ करतो। आज जे हवनाला बसणारे यजमान जे आहेत, आपण हात जोडून ओम नमो भगवते वासुदेवाय हा मंत्रोपचार करायचा आहे। प्रथमतः आम्ही ओंकार स्वरूपाचा 3 वेळा ओम असे उच्चार करणार आहोत, तरी आपण पाठीमागे म्हणायचं आहे। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ श्री नारायणाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री जगत्पालक श्री विष्णुवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ श्री महालक्ष्मी नमः। ॐ सर्वमंगलमांगल्यै शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ भयभ्यस्याहिनो देवी दुर्गे देवी नमोस्तुते। ॐ अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि द्विषो जहि। ॐ शांति शांति शांति। आता होमविधी प्रारंभ होणार आहे। प्रथमतः आपण गंगेला आव्हान करून घ्यायचं आहे। आपल्याजवळ कलश आहे, त्या कलशाला असे हात लावायचा पाण्याचा भरलेला। ओम कलश गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु। ओम गंगा मातायै ते नमो नमः। गंगा मैयायै ते नमो नमः। आता थोडंसं जल घ्यायचं, आपल्या पूजेच्या साहित्यावर पाणी प्रक्षेपण करायचं आहे। ओम अपशर्पंतु ये भूता सर्वलोक शिवाज्ञया। आणि स्वतः यजमानाने आपल्या मस्तकावर हे करून घ्यायचं आहे, शिरावर। ओम शांती शांती शांती। आता आपण डाव्या हाताने उजव्या हातात जल घ्यायचा, 3 वेळा बोटाला स्पर्श करून खाली सोडायचा आहे। ओम केशवाय नमः स्वाहा। ओम माधवाय नमः स्वाहा। ओम गोविंदाय नमः स्वाहा। ओम पद्मनाभाय नमः। चौथ्यांदा आपण जल घेऊन हात धुवून घ्यायचा आहे आणि डोळ्याला पाणी लावून घ्यायचा आणि थोडंसं जल आपल्या हातामध्ये धरायचा आणि 2 दाणा अक्षता आपला उजव्या हातावर ठेवायचा। आणि आज यजमान जे पूजाला बसलेले आहेत त्यांनी आपले सौभाग्यवती त्यांचा हात असं खाली धरायचा आहे। हरि ओम विष्णो विष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणो द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य पश्चिमप्रदेशे महाराष्ट्रप्रदेशे पिम्प्रीचिञ्चवडग्रामस्य आर्यावर्तकदेशे नदीतीरस्य भीमाभामा इन्द्रायणी नदीतीरस्य संत महात्मा नगरमध्यस्य एवं गुणविशेषणविशिष्टायां श्रीमन्नृप शालिवाहन श्रीशके 1942 शार्वरी नाम संवत्सरे मासोत्तममासे अधिकमासे कृष्णपक्षे चतुर्थी तिथि परमा पंचमी तिथि सिद्धि योग कृतिका नाम नक्षत्र बालव नामकरण परम कौलव नामकरण एवं गुण विशेषण विशिष्टायां अस्य चंद्रराशि वृषभे सूर्यराशि कने देवगुरु बृहस्पति धनुराशेषु यथा यथा स्थानेषु शुभमध्यस्यायते नमो नमः। भारत कल्याणार्थ विश्व कल्याणार्थ जन कल्याणार्थ प्रीत्यर्थ अहम विश्वे जायते नमो नमः। आता सर्व सद्भक्तांनी जसं आम्ही म्हणतो तसे आपण पाठीमागं म्हणायचं आहे। मम आत्मनः श्रुती स्मृती वेदोक्त पुराणोक्त आगमोक्त शास्त्रोक्त सर्व संपद इच्छित मध्ये कुलदैवत स्थानदैवत ग्रामदैवत इष्टदैवत सर्व ऋषिवर्ण्यां कृपाशीर्वाद सर्व गुरु कुलगुरु दीक्षागुरु मोक्षगुरु अस्य सर्व गुरुवर्याणां चरणमध्ये शिरसाष्टांग नमस्कार करोमि इति भारतोपरि आगत सर्व संकष्ट सर्व पीडा सर्व दुःख निवारणार्थं परिहारार्थं इति संकल्प सिद्ध्यर्थ अहं विश्वकल्याणार्थ जनकल्याणार्थ भारत कल्याणार्थ प्रत्यर्थे इति श्री गणेश याग श्री विष्णु याग श्री लक्ष्मी याग श्री कुबेर याग अस्य श्री महामृत्युंजय मृत्युंजय स्वामी नामनस्य अष्टोत्तर नामनस्य महायज्ञ अधिकमास निमित्त श्रावण मास तपोनुष्ठान आध्यात्मिक समिती पिंपरी चिंचवड पुणे सुसंस्थित नामनस्य संस्थापक अध्यक्ष श्री महेश स्वामी सह कुटुंब सह परिवारस्य बंधु ಬಳಗ मित्रादि सर्वे जनाः इति जनकल्याणार्थ प्रीत्यर्थे यजमानस्य गृहमध्ये सर्वद्वेष सर्वक्लेश सर्वपीडा सर्वदुःख निवारणार्थं परिहारार्थं इति संकल्प सिद्ध्यर्थ प्रतिदिवसे शिवरुद्राभिषेक आशीर्वचन यज्ञयाग महारुद्राभिषेक महायज्ञ प्रीत्यर्थ प्रथमतः गंगा गणपती आव्हान स्थापन पूजांच अष्टदिक्पालक दशदिक्पालक प्रीत्यर्थे अहम श्री गणेश पूजा प्रीत्यर्थ अहम होम हवनादि मम यजमानस्य नामनस्य मम गोत्रादि कुलगुरु कुलदेवता। आता यजमानांनी आपला आपला संपूर्ण नाव घ्यायचा आणि कुलदेवतेचा नाव घ्यायचा आणि कुलगुरु आणि आपला गोत्र घ्यायचा। आणि करिष्ये म्हणून खाली सोडून द्यायचा। ओम सुशांतिर्भवतु सन्मंगलानि भवन्तु बृहन्तु दीर्घमायुः अखंडित सुयश प्राप्त्यर्थं स्यायते नमो नमः। आता संकल्पविधी झाल्यानंतर सर्वीकडे जल शिंपडायचं आहे दहाही दिशांना। ओम पूर्वेंद्राय नमः, ओम पश्चिमे वरुणाय नमः, ओम दक्षिणे यमाय नमः, ओम उत्तरे श्री कुबेराय नमः, ओम अग्निदेवताय नमः, ओम वायुदेवताय नमः, ओम नैऋत्यदेवताय नमः, ओम ईशानदेवताय नमः, ओम ऊर्ध्वदिशाय ओम ब्रह्माय नमः, ओम पृथिव्यै नमः, ओम भूमातायै नमः, ओम जगज्जननी मातायै ते नमो नमः। ओम मातृभ्यो नमः, पितृभ्यो नमः, श्री गुरुभ्यो नमः, कुलदेवतायै ते नमो नमः। आता श्री गणपतीची पूजा करायचा आहे। ओम प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभव। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिश्च लभते नात्र संशयः। अष्टभ्यो वीरमाहेश्वरेभ्यश्च लिखित्वा यः समर्पयेत तस्य विद्या भवेत् सर्वां गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपति स्तोत्रं सम्पूर्णं। श्रीगणपति गजानन भगवान की जय, श्री रिद्धि सिद्धि विनायक भगवान की जय। आता कलशाचा पूजा करायचा आहे। ॐ कलशस्य मुखे रुद्रकण्ठे विष्णुः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागरः सर्वे सप्तद्वीपापसुन्दराः ऋग्वेदोऽथ यजुर्वेदो सामवेदो अथर्वणः अङ्गैश्च सविता सर्वे कलशं तु समाश्रितः गायत्री चैव सावित्री शान्तिपुष्टिकरे स्थिताः आयान्तु मम शान्त्यर्थं दुर्दक्षयकारकाः। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। गंगा माता की जय, गंगा मैया की जय। आता गणपती आणि कलशांची पूजा झाल्यानंतर अष्टदिक्पालकांना तिथेच हळदी कुंकू वाहून नमस्कार करायचा आहे। ओम गोविंद्राय नमः, पश्चिमे वरुणाय नमः, दक्षिणे यमाय नमः, उत्तरे श्री कुबेराय नमः, अग्निदेवताय नमः, वायुदेवताय नमः, नैऋत्यदेवताय नमः, ईशान देवताय नमो नमः। आता जे होमचे पायरे आहेत ते तिन्ही पायरीला पूजा करून घ्यायचं आहे। खालच्यापासून वरपर्यंत जायचं। ओम भूर्भुवः स्वाहा। ओम परमानंद बोधाब्धो निमग्न निजमूर्तये सांगोपांगमिदं स्नानं कल्पयामि प्रसीद मे शुद्धोदकेन स्नापयामि। ओम सुशान्तिर्भवतु सन्मङ्गलानि भवन्तु ब्रुवन्तु दीर्घमायुः अखंडित सुयश प्राप्त्यर्थं दीर्घमायुः। अथ श्री होमदेवताभ्यो नमो नमः। आता अग्निदेवतेला पूजा करायचा आहे। ओम अग्निमीळे पुरोहितं जिष्णोरस्वस्य वाजिनः सुरविनौकाकरस्माय नमो नमः। श्री अग्निदेवताय ते नमो नमः। श्री अग्निदेवता भगवान की जय। आता आपला कुलदेवता, स्थानदेवता, ग्रामदेवता आणि कुलगुरूंचा नामस्मरण करायचा आहे। ओम श्री कुलदेवताभ्यो नमो नमः, इष्टदेवताभ्यो नमो नमः, स्थानदेवताय ते नमो नमः, ग्रामदेवताय ते नमो नमः, सर्वकार्येषु यशप्राप्त्यर्थे श्री कुलदेवताभ्यो नमो नमः। आता अग्निदेवतेचा पूजा संपन्न झाला आणि आता आपण होमविधी प्रारंभ करणार आहोत। श्री गणपती श्री गजानन यांच्या नामानं सुरुवात होत आहे, प्रारंभ होणार आहे। सर्व सद्भक्तांनी सर्व कष्ट निवारणासाठी श्री गणेश महाराजांचा नाम जप करायचा आहे। ओम गं गणपतये नमः हा मंत्रोपचार करायचा आहे। ओम गं गणपतये नमः। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंति प्रचोदयात्। श्री गणपति गजानन भगवान की जय। ओम गं। गं गणपतये नमः स्वाहा। ॐ गजाननाय नमः स्वाहा। ॐ गणाध्यक्षाय नमः स्वाहा। ॐ विघ्नराजाय नमः स्वाहा। ॐ विनायकाय नमः स्वाहा। ॐ द्वैमातुराय नमः स्वाहा। ॐ द्विमुखाय नमः स्वाहा। ॐ प्रमुखाय नमः स्वाहा। ॐ सुमुखाय नमः स्वाहा। ॐ कृतिने नमः स्वाहा। ॐ सुप्रदीपाय नमः स्वाहा। ॐ सुखनिधये नमः स्वाहा। ॐ सुराध्यक्षाय नमः स्वाहा। ॐ सुरारिघ्नाय नमः स्वाहा। ॐ महागणपतये नमः स्वाहा। ॐ मान्याय नमः स्वाहा। ॐ महाकालाय नमः स्वाहा। ॐ महाबलाय नमः स्वाहा। ॐ हेरम्बाय नमः स्वाहा। ॐ रक्तजठराय नमः स्वाहा। ॐ रस्वग्रीवाय नमः स्वाहा। ॐ महोदराय नमः स्वाहा। ॐ महोत्सवाय नमः स्वाहा। ॐ मदोत्कटाय नमः स्वाहा। ॐ महावीराय नमः स्वाहा। ॐ मन्त्रिणे नमः स्वाहा। ॐ मङ्गलस्वराय नमः स्वाहा। ॐ प्रमदाय नमः स्वाहा। ॐ प्रथमाय नमः स्वाहा। ॐ प्राज्ञाय नमः स्वाहा। ॐ विघ्नकर्त्रे नमः स्वाहा। ॐ विघ्नन्त्रे नमः स्वाहा। ॐ विश्वनेत्रे नमः स्वाहा। ॐ विराट्पतये नमः स्वाहा। ॐ श्रीपतये नमः स्वाहा। ॐ वाक्पतये नमः स्वाहा। ॐ शृङ्गारिणे नमः स्वाहा। ॐ आश्रितवत्सलाय नमः स्वाहा। ॐ शिवप्रियाय नमः स्वाहा। ॐ शीघ्रकारिणे नमः स्वाहा। ॐ शाश्वताय नमः स्वाहा। ॐ बलाय नमः स्वाहा। ॐ बलोत्थिताय नमः स्वाहा। ॐ भवात्मजाय नमः स्वाहा। ॐ पुराणपुरुषाय नमः स्वाहा। ॐ पूष्णे नमः स्वाहा। ॐ पुष्पोरोत्तीर्थवारिणे नमः स्वाहा। ॐ अग्रगण्याय नमः स्वाहा। ॐ अग्रपूज्याय नमः स्वाहा। ॐ अग्रगामिने नमः स्वाहा। ॐ मन्त्रकृते नमः स्वाहा। ॐ चामीकरप्रभाय नमः स्वाहा। ॐ सर्वाय नमः स्वाहा। ॐ सर्वकर्त्रे नमः स्वाहा। ॐ सर्वोपास्याय नमः स्वाहा। ॐ सर्वनेत्रे नमः स्वाहा। ॐ सर्वसिद्धिप्रदाय नमः स्वाहा। ॐ सर्वसिद्धये नमः स्वाहा। ॐ पञ्चहस्ताय नमः स्वाहा। ॐ पार्वतीनन्दनाय नमः स्वाहा। ॐ प्रभवे नमः स्वाहा। ॐ कुमारगुरवे नमः स्वाहा। ॐ अक्षोभ्याय नमः स्वाहा। ॐ कुञ्जरासुरभञ्जनाय नमः स्वाहा। ॐ प्रमोदाय नमः स्वाहा। ॐ मोदकप्रियाय नमः स्वाहा। ॐ कान्तिमते नमः स्वाहा। ॐ धृतिमते नमः स्वाहा। ॐ कामिने नमः स्वाहा। ॐ कपित्थवनप्रियाय नमः स्वाहा। ॐ ब्रह्मचारिणे नमः स्वाहा। ॐ ब्रह्मरूपिणे नमः स्वाहा। ॐ ब्रह्मविद्यानिदानभुवे नमः स्वाहा। ॐ जिष्णवे नमः स्वाहा। ॐ विष्णुप्रियाय नमः स्वाहा। ॐ भक्तजीविताय नमः स्वाहा। ॐ जीतमन्मथाय नमः स्वाहा। ॐ यक्ष किन्नरसेविताय नमः स्वाहा। ॐ ऐश्वर्यप्रदाकारणाय नमः स्वाहा। ॐ जायसे नमः स्वाहा। ॐ यक्षकिन्नेरसेविताय नमः स्वाहा। ॐ गङ्गासुताय नमः स्वाहा। ॐ गणाधीशाय नमः स्वाहा। ॐ गम्भीरनिनदाय नमः स्वाहा। ॐ वटवे नमः स्वाहा। ॐ अभीष्टवरदायिने नमः स्वाहा। ॐ ज्योतिषे नमः स्वाहा। ॐ भक्तनिधये नमः स्वाहा। ॐ भावगम्याय नमः स्वाहा। ॐ मङ्गलप्रदाय नमः स्वाहा। ॐ अव्यक्ताय नमः स्वाहा। ॐ अप्राकृतपराक्रमाय नमः स्वाहा। ॐ सत्यधर्मिणे नमः स्वाहा। ॐ सखये नमः स्वाहा। ॐ सरसाम्बुनिधये नमः स्वाहा। ॐ महेशाय नमः स्वाहा। ॐ दिव्याङ्गाय नमः स्वाहा। ॐ मणिकिङ्किणिमेघालाय नमः स्वाहा। ॐ समस्तदेवतामूर्तये नमः स्वाहा। ॐ सहिष्णवे नमः स्वाहा। ॐ सततोत्थिताय नमः स्वाहा। ॐ विघातकारिणे नमः स्वाहा। ॐ विश्वकदृशे नमः स्वाहा। ॐ विश्वरक्षाकृते नमः स्वाहा। ॐ कल्याणगुरवे नमः स्वाहा। ॐ उन्मत्तवेषाय नमः स्वाहा। ॐ अपराजिते नमः स्वाहा। ॐ समस्तजगदाधाराय नमः स्वाहा। ॐ सर्वैश्वर्यप्रदाय नमः स्वाहा। ॐ अक्रान्तचिच्चित्प्रभवे नमः स्वाहा। ॐ श्रीविघ्नेश्वराय नमः स्वाहा। ॐ विष्णुप्रियाय नमः स्वाहा। ॐ स्वाहा। अथ श्री गणपति अष्टोत्तरनामस्य विनियोगः। श्री विष्णवे नमः। अथ श्री विष्णु अष्टोत्तर शतनामे होमे प्रारम्भः। ॐ श्री विष्णवे नमः स्वाहा। ॐ श्री कृष्णाय नमः स्वाहा। ॐ केशवाय नमः स्वाहा। ॐ केशचन्द्रवे नमः स्वाहा। ॐ सनातनाय नमः स्वाहा। ॐ कंसारये नमः स्वाहा। ॐ धेनुकारये नमः स्वाहा। ॐ शिशुपालरिपवये नमः स्वाहा। ॐ प्रभुवे नमः स्वाहा। ॐ यशोदानन्दनाय नमः स्वाहा। ॐ शौरये नमः स्वाहा। ॐ पुण्डरीकनिभीक्षणाय नमः स्वाहा। ॐ दामोदराय नमः स्वाहा। ॐ जगन्नाथाय नमः स्वाहा। ॐ जगत्कर्त्रे नमः स्वाहा। ॐ जगत्प्रियाय नमः स्वाहा। ॐ श्रीनारायणाय नमः स्वाहा। ॐ परिध्वंसिने नमः स्वाहा। ॐ वामनाय नमः स्वाहा। ॐ अदितिनन्दनाय नमः स्वाहा। ॐ श्रीविष्णवे नमः स्वाहा। ॐ यदुकुलश्रेष्ठाय नमः स्वाहा। ॐ वासुदेवाय नमः स्वाहा। ॐ सुप्रदाय नमः स्वाहा। ॐ अनन्ताय नमः स्वाहा। ॐ कैटभारये नमः स्वाहा। ॐ मल्लजिते नमः स्वाहा। ॐ नरकान्तकाय नमः स्वाहा। ॐ अच्युताय नमः स्वाहा। ॐ श्रीधराय नमः स्वाहा। ॐ श्रीमते नमः स्वाहा। ॐ श्रीपतये नमः स्वाहा। ॐ पुरुषोत्तमाय नमः स्वाहा। ॐ गोविन्दाय नमः स्वाहा। ॐ वनमालिने नमः स्वाहा। ॐ ऋषिकेशाय नमः स्वाहा। ॐ अखिलार्तिघ्ने नमः स्वाहा। ॐ नृसिंहाय नमः स्वाहा। ॐ दैत्यशत्रवे नमः स्वाहा। ॐ मत्स्यदेवाय नमः स्वाहा। ॐ जगन्मयाय नमः स्वाहा। ॐ भूमिधारिणे नमः स्वाहा। ॐ महाकूर्माय नमः स्वाहा। ॐ वराहाय नमः स्वाहा। ॐ पृथिवीपतये नमः स्वाहा। ॐ वैकुण्ठाय नमः स्वाहा। ॐ पीतवाससे नमः स्वाहा। ॐ चक्रपाणये नमः स्वाहा। ॐ गदाधराय नमः स्वाहा। ॐ शङ्खभृते नमः स्वाहा। ॐ पद्मपाणये नमः स्वाहा। ॐ नन्दकिने नमः स्वाहा। ॐ गरुडध्वजाय नमः स्वाहा। ॐ चतुर्भुजाय नमः स्वाहा। ॐ महासत्त्वाय नमः स्वाहा। ॐ महाबुद्धये नमः स्वाहा। ॐ महाभुजाय नमः स्वाहा। ॐ महातेजसे नमः स्वाहा। ॐ महाबाहुप्रियाय नमः स्वाहा। ॐ महोत्सवाय नमः स्वाहा। ॐ प्रभवे नमः स्वाहा। ॐ श्रीविष्णुक्सेनाय नमः स्वाहा। ॐ शार्घिणे नमः स्वाहा। ॐ पद्मनाभाय नमः स्वाहा। ॐ जनार्दनाय नमः स्वाहा। ॐ तुलसीवल्लभाय नमः स्वाहा। ॐ अपराय नमः स्वाहा। ॐ परेशाय नमः स्वाहा। ॐ परमेश्वराय नमः स्वाहा। ॐ परमक्लेशहरिणे नमः स्वाहा। ॐ परत्र सुखदाय नमः स्वाहा। ॐ परस्मै नमः स्वाहा। ॐ हृदयस्थाय नमः स्वाहा। ॐ अम्बरस्थाय नमः स्वाहा। ॐ अयाय नमः स्वाहा। ॐ मोहदाय नमः स्वाहा। ॐ मोहनाशनाय नमः स्वाहा। ॐ समस्तपातकध्वंसिने नमः स्वाहा। ॐ महाबलबलान्तकाय नमः स्वाहा। ॐ रुक्मिणीरमणाय नमः स्वाहा। ॐ रुक्मी प्रतिज्ञाखण्डनाय नमः स्वाहा। ॐ महते नमः स्वाहा। ॐ रामबद्धाय नमः स्वाहा। ॐ क्लेशहरिणे नमः स्वाहा। ॐ गोवर्धनधराय नमः स्वाहा। ॐ हरये नमः स्वाहा। ॐ भूतनारये नमः स्वाहा। ॐ मुष्टिकारये नमः स्वाहा। ॐ यमलार्जुनभञ्जनाय नमः स्वाहा। ॐ उपेन्द्राय नमः स्वाहा। ॐ विश्वमूर्तये नमः स्वाहा। ॐ व्योमपालाय नमः स्वाहा। ॐ सनातनाय नमः स्वाहा। ॐ परमात्मने नमः स्वाहा। ॐ परब्रह्मणे नमः स्वाहा। ॐ प्रणतार्तिविनाशनाय नमः स्वाहा। ॐ त्रिविक्रमाय नमः स्वाहा। ॐ महामायाय नमः स्वाहा। ॐ योगविदे नमः स्वाहा। ॐ विश्वसर्वसे नमः स्वाहा। ॐ श्रीनिधये नमः स्वाहा। ॐ श्रीनिवासाय नमः स्वाहा। ॐ यज्ञवक्त्रे नमः स्वाहा। ॐ सुखप्रदाय नमः स्वाहा। ॐ यज्ञेश्वराय नमः स्वाहा। ॐ रावणारये नमः स्वाहा। ॐ प्रलम्बघ्नाय नमः स्वाहा। ॐ अक्षयाय नमः स्वाहा। ॐ अव्ययाय नमः स्वाहा। ॐ श्रीविष्णवे नमः स्वाहा। ॐ अग्नये स्वाहा। अग्नयेदं नमः। आबा उपस्पृश्य हाताला दोन जर पाणी लावून घ्या आणि हळदी कुंकू वाहून नमस्कार करा। शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सर्वसङ्कटपरिहारार्थस्य श्रीमहालक्ष्मी नमो नमः। ॐ श्रीमहालक्ष्मी नमः स्वाहा। ॐ प्रकृतयै नमः स्वाहा। ॐ विकृतयै नमः स्वाहा। ॐ विद्यायै नमः स्वाहा। ॐ सर्वभूतहितप्रदायै नमः स्वाहा। ॐ श्रद्धायै नमः स्वाहा। ॐ विभूत्यै नमः स्वाहा। ॐ सुरभ्यै नमः स्वाहा। ॐ परमात्मिकायै नमः स्वाहा। ॐ वाचे नमः स्वाहा। ॐ पद्मालयायै नमः स्वाहा। ॐ पद्मायै नमः स्वाहा। ॐ शुच्यै नमः स्वाहा। ॐ स्वाहायै नमः स्वाहा। ॐ स्वधायै नमः स्वाहा। ॐ धन्यायै नमः स्वाहा। ॐ हिरण्मये नमः स्वाहा। ॐ श्रीलक्ष्म्यै नमः स्वाहा। ॐ नित्यपुष्टायै नमः स्वाहा। ॐ विभावरे नमः स्वाहा। ॐ आदित्यै नमः स्वाहा। ॐ दित्यै नमः स्वाहा। ॐ दीप्तायै नमः स्वाहा। ॐ वसुधायै नमः स्वाहा। ॐ वसुधारिण्यै नमः स्वाहा। ॐ कमलायै नमः स्वाहा। ॐ कान्तायै नमः स्वाहा। ॐ कामाक्ष्यै नमः स्वाहा। ॐ क्रोधसम्भवायै नमः स्वाहा। ॐ अनुग्रहपरायै नमः स्वाहा। ॐ वृद्धये नमः स्वाहा। ॐ अनघायै नमः स्वाहा। ॐ हरिवल्लभायै नमः स्वाहा। ॐ अशोकायै नमः स्वाहा। ॐ अमृतायै नमः स्वाहा। ॐ दीप्तायै नमः स्वाहा। ॐ लोकशोकविनाशिन्यै नमः स्वाहा। ॐ धर्मनिलयायै नमः स्वाहा। ॐ करुणायै नमः स्वाहा। ॐ लोकमात्रे नमः स्वाहा। ॐ पद्मप्रियायै नमः स्वाहा। ॐ पद्महस्तायै नमः स्वाहा। ॐ पद्माक्षयै नमः स्वाहा। ॐ पद्मसुन्दर्यै नमः स्वाहा। ॐ पद्मोद्भवायै नमः स्वाहा। ॐ पद्ममुख्यै नमः स्वाहा। ॐ पद्मनाभप्रियायै नमः स्वाहा। ॐ रमायै नमः स्वाहा। ॐ पद्ममालाधरायै नमः स्वाहा। ॐ देव्यै नमः स्वाहा। ॐ पद्मिन्यै नमः स्वाहा। ॐ पुण्यगन्धायै नमः स्वाहा। ॐ सुप्रसन्नायै नमः स्वाहा। ॐ प्रसादाभिमुख्यै नमः स्वाहा। ॐ प्रभायै नमः स्वाहा। ॐ चन्द्रवदनायै नमः स्वाहा। ॐ चन्द्रायै नमः स्वाहा। ॐ चन्द्रसहोदर्यै नमः स्वाहा। ॐ चतुर्भुजायै नमः स्वाहा। ॐ चन्द्ररूपायै नमः स्वाहा। ॐ इन्दिरायै नमः स्वाहा। ॐ इन्दुशितुलायै नमः स्वाहा। ॐ आह्लादजनन्यै नमः स्वाहा। ॐ श्रीकृते नमः स्वाहा। ॐ पुष्टे नमः स्वाहा। ॐ शिवायै नमः स्वाहा। ॐ शिवकर्ये नमः स्वाहा। ॐ सत्यै नमः स्वाहा। ॐ विमलायै नमः स्वाहा। ॐ विश्वजनन्यै नमः स्वाहा। ॐ तुष्ट्यै नमः स्वाहा। ॐ दारिद्र्यनाशिन्यै नमः स्वाहा। ॐ प्रीतिपुष्करिण्यै नमः स्वाहा। ॐ शुक्लमाल्याम्बरायै नमः स्वाहा। ॐ शान्तायै नमः स्वाहा। ॐ श्रियै नमः स्वाहा। ॐ भास्कर्यै नमः स्वाहा। ॐ बिल्वनिलयायै नमः स्वाहा। ॐ वरारोहायै नमः स्वाहा। ॐ यशस्विन्यै नमः स्वाहा। ॐ वसुन्धरायै नमः स्वाहा। ॐ उदाराङ्गायै नमः स्वाहा। ॐ हरिण्यै नमः स्वाहा। ॐ हेममालिन्यै नमः स्वाहा। ॐ धनधान्यकरे नमः स्वाहा। ॐ सिद्धये नमः स्वाहा। ॐ स्मरेण सौम्यायै नमः स्वाहा। ॐ शुभप्रदायै नमः स्वाहा। ॐ रूपवेश्मगतानन्दायै नमः स्वाहा। ॐ श्रीवरलक्ष्म्यै नमः स्वाहा। ॐ सुप्रदायै नमः स्वाहा। ॐ शुभायै नमः स्वाहा। ॐ हिरण्यप्राकारायै नमः स्वाहा। ॐ समुद्रतनयायै नमः स्वाहा। ॐ जयायै नमः स्वाहा। ॐ मङ्गलायै नमः स्वाहा। ॐ देव्यै नमः स्वाहा। ॐ श्रीविष्णुवृक्षस्थलस्थितायै नमः स्वाहा। ॐ विष्णुपत्न्यै नमः स्वाहा। ॐ प्रसन्नाक्ष्म्यै नमः स्वाहा। ॐ श्रीनारायण समाश्रितायै नमः स्वाहा। ॐ दारिद्र्यध्वंसिन्यै नमः स्वाहा। ॐ सर्वोपद्रववारिण्यै नमः स्वाहा। ॐ श्रीनवदुर्गायै नमः स्वाहा। ॐ श्रीमहाकाಳ್यै नमः स्वाहा। ॐ श्री ब्रह्मा विष्णु शिवात्मिकायै नमः स्वाहा। ॐ त्रिकालज्ञानसम्पन्नायै नमः स्वाहा। ॐ श्री भुवनेश्वर्यै नमः स्वाहा। ॐ श्री महालक्ष्मी अष्टोत्तरशतनामे विनियोगः। श्री महालक्ष्मी माता की जय। आप उपस्पृश्य हाताला पाणी लावून घ्या आणि हळदी कुंकू वाहून नमस्कार करा। श्री कुबेराष्टोत्तरशतनाम प्रारंभः। ओम श्री कुबेराय नमः स्वाहा। ओम धनदाय नमः स्वाहा। ओम श्रीमदे नमः स्वाहा। ओम यक्षेशाय नमः स्वाहा। ओम गुह्यकेश्वराय नमः स्वाहा। ओम निधीशाय नमः स्वाहा। ओम शंकर सखाय नमः स्वाहा। ओम श्री महालक्ष्मी निवास भुवये नमः स्वाहा। ओम महापद्य निवेशाय नमः स्वाहा। ओम पूर्णाय नमः स्वाहा। ओम पद्मनिधीश्वराय नमः स्वाहा। ओम शंखाख्य निधिनाथाय नमः स्वाहा। ओम मकराख्य निधि प्रयाय नमः स्वाहा। ओम सुखछाप निधिनायकाय नमः स्वाहा। ओम मुकुंद निधिनायकाय नमः स्वाहा। ओम कुंदाख्य निधिनाथाय नमः स्वाहा। ओम नीलनित्याधिपाय नमः स्वाहा। ओम महते नमः स्वाहा। ओम गुरनित्याधिपाय नमः स्वाहा। ओम पूज्याय नमः स्वाहा। ओम श्री लक्ष्मी साम्राज्यदायकाय नमः स्वाहा। ओम नीलपिलापतये नमः स्वाहा। ओम कोशाधीशाय नमः स्वाहा। ओम पुरोधीशाय नमः स्वाहा। ओम अश्वरूपाय नमः स्वाहा। ओम विश्ववन्द्याय नमः स्वाहा। ओम विशेषज्ञानानाय नमः स्वाहा। ओम विशारदाय नमः स्वाहा। ओम नलकूभरनाथाय नमः स्वाहा। ओम मणिग्रीवपित्रे नमः स्वाहा। ओम गूढमन्त्राय नमः स्वाहा। ओम वैश्रवणाय नमः स्वाहा। ओम चित्रलेखमनप्रियाय नमः स्वाहा। ओम एकपिङ्काय नमः स्वाहा। ओम अलकाधीशाय नमः स्वाहा। ओम पौलस्त्याय नमः स्वाहा। ओम नरवाहनाय नमः स्वाहा। ओम कैलासशैलनिलयाय नमः स्वाहा। ओम राज्यदाय नमः स्वाहा। ओम रावणाग्रजाय नमः स्वाहा। ओम चित्रचैत्ररथाय नमः स्वाहा। ओम उद्यानविहाराय नमः स्वाहा। ओम सुकुतूहलाय नमः स्वाहा। ओम महोत्सवाय नमः स्वाहा। ओम महाप्राज्ञाय नमः स्वाहा। ओम सदा पुष्पकवाहनाय नमः स्वाहा। ओम सार्वभौमाय नमः स्वाहा। ओम अङ्गनाथाय नमः स्वाहा। ओम सोमाय नमः स्वाहा। ओम सौमदिकेश्वराय नमः स्वाहा। ओम पुण्यात्मने नमः स्वाहा। ओम पुरोहित श्रिये नमः स्वाहा। ओम सर्वपुण्यजनेश्वराय नमः स्वाहा। ओम नित्यकीर्तये नमः स्वाहा। ओम लङ्काप्राक्तननायकाय नमः स्वाहा। ओम यक्षाय नमः स्वाहा। ओम परमशान्तात्मने नमः स्वाहा। ओम यक्षराजे नमः स्वाहा। ओम यक्ष्मणिविरुद्धाय नमः स्वाहा। ओम किन्नरेश्वराय नमः स्वाहा। ओम किं पुरुषनाथाय नमः स्वाहा। ओम गड्डायुधाय नमः स्वाहा। ओम वशिने नमः स्वाहा। ओम ईशानदक्षपार्श्वस्थाय नमः स्वाहा। ओम वायुनाम समाश्रयाय नमः स्वाहा। ओम धर्ममार्गेकनिरताय नमः स्वाहा। ओम धर्म सम्मुख संस्थितांगाय नमः स्वाहा। ओम नित्येशाय नमः स्वाहा। ओम नित्येश्वराय नमः स्वाहा। ओम धनाध्यक्षाय नमः स्वाहा। ओम श्री अष्टलक्षा श्रीतालयाय नमः स्वाहा। ओम मनुष्य धर्मण्ये नमः स्वाहा। ओम सकृताय नमः स्वाहा। ओम कोशलक्ष्मी समाश्रिताय नमः स्वाहा। ओम श्री धनलक्ष्मी नित्यवासाय नमः स्वाहा। ओम श्री धान्यलक्ष्मी निवास भुवये नमः स्वाहा। ओम श्री अश्वलक्ष्मी सदावासाय नमः स्वाहा। ओम श्री गजलक्ष्मी स्थिरालयाय नमः स्वाहा। ओम श्री राजलक्ष्मी जन्मगेहाय नमः स्वाहा। ओम श्री धैर्यलक्ष्मी कृपाश्रयाय नमः स्वाहा। ओम अखंडैश्वर्य संयुक्ताय नमः स्वाहा। ओम नित्यानंदाय नमः स्वाहा। ओम सुखाश्रयाय नमः स्वाहा। ओम नित्यतृप्ताय नमः स्वाहा। ओम निधिनेत्रे नमः स्वाहा। ओम निराशाय नमः स्वाहा। ओम निरुपद्रवाय नमः स्वाहा। ओम नित्यकामाय नमः स्वाहा। ओम निराकांक्षाय नमः स्वाहा। ओम निरुपाधिकवासभुवये नमः स्वाहा। ओम शांताय नमः स्वाहा। ओम सर्वगुणभेदोपेताय नमः स्वाहा। ओम सर्वज्ञाय नमः स्वाहा। ओम सर्वसम्मताय नमः स्वाहा। ओम सर्वाणिक करुणाप्राप्ताय नमः स्वाहा। ओम सर्वाणि करुणापत्राय नमः स्वाहा। ओम सदानंद कृपालयाय नमः स्वाहा। ओम गंधर्वकुल संसेव्याय नमः स्वाहा। ओम सौगंधिक कुसुम प्रियाय नमः स्वाहा। ओम स्वर्णनगरीवासाय नमः स्वाहा। ओम निधिपीठ समाश्रिताय नमः स्वाहा। ओम महामेरुद्रस्तायने नमः स्वाहा। ओम महर्षिगण संस्तुताय नमः स्वाहा। ओम तुष्टाय नमः स्वाहा। ओम शूर्पणखा ज्येष्ठाय नमः स्वाहा। ओम शिव पूजारथाय नमः स्वाहा। ओम अनघाय नमः। चंद्रशेखर पूजये नमः स्वाहा। ओम राजराजाय नमः स्वाहा। ओम श्री कुबेराय नमः स्वाहा। ओम अग्नये स्वाहा। अग्नये नमः नमः। अव उपस्पृश्य हाताला पाणी लावून या पूजा करा अग्निदेवतेचा। ओम श्री गुरुभ्यो नमो नमः। अथ श्री सर्वसद्भक्तानां यैते नमो नमः। ओम श्री गुरुभ्यो नमो नमः। सर्व सद्भक्तांनी या कोरोना महामारीमध्ये आपण आता घराच्या बाहेर निघू शकत नाही, तरी सर्व सद्भक्तांनी घरात बसून हा जो लाईव्ह होम महायज्ञ आपण बघत आहात, ते आता सर्व सद्भक्तांनी हा हवनाचा लाभ घ्यायचा आहे। आता सर्व कष्ट आणि सर्व रोग निवारणासाठी श्री मृत्युंजय स्वामींचा 108 षटाष्टोत्तर नामाना पूजा संपन्न होणार आहे, तरी सर्व सद्भक्तांनी याचा लाभ घ्यायचा आहे। श्री मृत्युंजय स्वामी नमो नमः। सकल सद्भक्तानां आयुः आरोग्य ऐश्वर्य प्राप्त्यर्थस्य श्री मृत्युंजय स्वामी नमो नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। प्रमुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं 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 यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। हे मृत्युंजय स्वामी ते नमो नमः। सकल सद्भक्तानां ते आयुः आरोग्य ऐश्वर्य प्राप्त्यर्थं दीर्घमायुः। सर्व सद्भक्तांनी आता होमाचा आणि ह्या यागाचा। आरंभ झालेला आहे. तुम्ही त्याचा प्रसाद घेतलेला आहात. ज्या भक्तांना हवनासाठी बसायचं आहे त्या भक्तांनी आपलं नाव श्री महेश स्वामी यांच्याकडे द्यायचं आहे. तरी सर्व सद्भक्त होमासाठी नाव देत आहेत. तरी अजून कोण असेल तर त्यांना तुम्ही सांगा आणि आपल्या नातेवाईकांना, मित्रमंडळींना सांगा की या हवनाचा आणि सकाळच्या सत्रामध्ये श्री शिवरुद्राभिषेक आणि शिवाष्टोत्तर नामावली हा जो आहे महारुद्राभिषेक आणि महायज्ञ आहे, हा म्हणजे हा भारत नव्हे तर अख्खा पूर्ण जगालाच व्यापलेला हा कोरोना महामारी विषाणू लवकरात लवकर संपुष्टात यावा, निवारण व्हावा म्हणून हा जो आम्ही संकल्प केलेला आहे महारुद्राभिषेक आणि महाविष्णू याग आणि लक्ष्मी यागाचा, हा संकल्प पूर्ण नेण्यासाठी सर्व सद्भक्त आपण नेहमी तयार आहात आणि तुम्ही मदतही करू लागला आहात आणि पूजेला सुद्धा बसू लागलेला आहात. विशेष म्हणजे फक्त महाराष्ट्र नव्हे, कर्नाटक नव्हे, आंध्र नाही, गुजरात नाही, तर साता समुद्राच्या पलीकडे अमेरिका, जर्मन, रशिया याहून सुद्धा त्यांनी पूजेला आणि होमाला लाईव्ह बघत असतात. त्यांनी सुद्धा आपलं नाव नोंदवलेलं आहे. त्या सद्भक्तांना सुख, शांती, समाधान प्राप्त व्हावं म्हणून आम्ही श्री विष्णू लक्ष्मीचरणी हेच प्रार्थना करतो. आता काही क्षणात आरती प्रारंभ होत आहे. सर्व सद्भक्तगणाने आपण हात जोडून ओम नमो भगवते वासुदेवाय हा मंत्रोपचार करायचा आहे. ओम नैवेद्यं षड्रसोपेतं नानावक्षसमन्वितं दधिक्षीरोर्ध्वभेदं नैवेद्यां दिशे स्वार्घ्यं पाणीयं समर्पयामि, भवपाणीयं समर्पयामि. शम्भुनाथाय जय नमो नमः. भोलेनाथाय ते नमो नमः. श्री महालक्ष्मी महाविष्णु भगवानाय ते नमो नमः. ओम नमः शिवाय. इसमें थोड़ा दूध डालो आगे। आता आरती प्रारंभ होणार आहे. श्री नमो नमः. श्री महालक्ष्मी माता की जय. श्री नवदुर्गा माता की जय. श्री गणपती गजानन भगवान की जय. सुखकर्ता दुःखहर्ता वाता विघ्नाची नुरवी पुरवी प्रेम कृपा दयाचे सर्वांगी सुंदर उठ शेंदुराची कंठी जळके माळ मुक्ता फळाची. जय देव जय देव जय मंगलमूर्ती ओ श्री मंगलमूर्ती. दर्शन मात्रे मान स्मरणे मात्रे मान कामना पूर्ती. जय देव जय देव. रत्नखचित फरा तुझ गौरी कुमरा चंदनाची ओटी कुमकुम केश्वरा हिरे जनित मुकुट शोभतो भारा ऋणधुणती नूपुरे चरणी घागरिया. जय देव जय देव जय मंगलमूर्ती ओ श्री मंगलमूर्ती. दर्शन मात्रे मान स्मरणे मात्रे मान कामना पूर्ती. जय देव जय देव. लंबोदर पीतांबर फणिवर वंदना सरळ तोंड वक्र कुंड प्रियनैना दास रामाचा वाटवावे सजना संकष्टी पावावे निर्वांगी रक्षावे सुरवर वंदना. जय देव जय देव जय मंगलमूर्ती ओ श्री मंगलमूर्ती. दर्शन मात्रे मान स्मरणे मात्रे मान कामना पूर्ती. दुर्घे दुर्घट भारी तुझ विन संसारी अनाथ नाथे अंबे करुणा विस्तारे वारी वारी जन्म मरणाते वारी हारी पडलो आता संकट निवारी. जय देवी जय देवी जय महिषासुरमर्दनी हो दैत्यासुरमर्दने सुरवर ईश्वर वरदे तारक संजीवनी. जय देवी जय देवी. त्रिभुवन भुवनी पाहता तुझैसी नाही सारी श्रमले परंतु न बोलवे काही साही विवाद करिता पडलो प्रवाही. ते तू भक्ता लागी तेषु दासा लागी पावसी रवलाही. जय देवी जय देवी. देवी जय देवी। प्रसन्न वदने प्रसन्न होसी निजदासा, क्लेशापासून सोडी दुःखापासून सोडी तोडी भवपाशा। अंबे तुझ वाचून कोण पूर्विलाशा, नरहर तल्लीन झाला पद पंकजलेशा। जय देवी जय देवी जय महिषासुरमर्दनी हो दैत्यासुरमर्दने, सुरवर ईश्वर वरदे तारक संजीवनी। जय देवी जय देवी। हर ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं सहितं नमामि। कर्पूरदीपं निराजयामि। ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कूर्महे, समे कामकामाशिवयं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ नारायणाय नमः, वासुदेवाय नमः, सच्चिदानन्दस्वरूपिणे नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ गं गणपतये नमः। इति मन्त्रपुष्पाञ्जलि श्री गणेश विष्णु लक्ष्मी शिवपार्वती चरणमध्ये अर्पणं करोमि। श्री भोलेनाथ भगवान की जय, श्री शंभुनाथ भगवान की जय, श्री लक्ष्मी विष्णु भगवान की जय। गणपति बप्पा मोरया, मंगलमूर्ती मोरया। आता खाली बसून आपल्याला क्षमा प्रार्थना करायचा आहे। ॐ सुशान्तिर्भवतु, सन्मङ्गलानि भवन्तु, भवन्तु दीर्घमायुः। ॐ देवीं वाचमजनन्तदेवायस्यायते नमो नमः। ॐ सुशान्तिर्भवतु, सन्मङ्गलानि भवन्तु, भवन्तु दीर्घमायुः। अखण्डितसूयशप्राप्त्यर्थस्यायते नमो नमः। आता आपण आता क्षमा प्रार्थना प्रारंभ करणार आहोत। अपराध सहस्राणि क्रियन्ते हर्निशं मया, दासोऽयमिति मामत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं, पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी, यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा च जगदम्बैति चोच्चरेत, या गतिं समवाप्नोति न तां ब्रह्मदासुराः। कापरास्मै शरणं प्राप्तस्त्वं जगदम्बिके, इदानीमिकमनभ्योऽहं यथेच्छसि तथा कुरु। अज्ञानविस्मृतं भ्रान्तं सम्मनकम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्द विग्रहे, गुरुणाचारमीमां प्रीत्या प्रसीद परमेश्वरी। गुह्यादि गुह्यो गोप्तृत्वं गुरुणः स्मृतं कृतं जपं, सिद्धिर्भवतु मे देवी त्वत्प्रसाद तत्सुरेश्वरी। जगदम्ब जगदम्ब उदयोस्तु। श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती राजराजेश्वरी आई साहेब श्री अम्बा माता की जय, श्री नवदुर्गा माता की जय, श्री महालक्ष्मी माता की जय। जय मंगलम जय नमः पार्वती शिव हर हर महादेव। धर्म की जय हो, धर्म की जय हो, अधर्म का नाश हो, अधर्म का नाश हो, प्राणियों में सद्भावना हो, प्राणियों में सद्भावना हो, विश्व का कल्याण हो, विश्व का कल्याण हो, गो हत्या बंद करो, गो हत्या बंद करो, गो माता की जय हो, गो माता की जय हो। ओम पार्वती पते शिव हर हर महादेव। श्री लक्ष्मी विष्णु भगवान की जय, श्री कुबेर भगवान की जय, धन्वंतरी माता की जय। सर्व सद्भक्तांना कळवण्यात येते की या अधिक मासामध्ये पूर्ण महिनाभर महारुद्राभिषेक आणि महायज्ञ सुरुवात झालेला आहे, प्रारंभ झालेला आहे। तरी सर्व सद्भक्तांनी आपापला नाव जो आहे आपण श्री महेश स्वामी यांच्याकडे द्यायचं आहे। आपलं नाव, गोत्र आणि कुलगुरू यांचं नाव द्यायचं आहे आणि कुलदेवतेचं पण नाव द्यायचं आहे। तर सर्व सद्भक्तांनी या पूजेमध्ये सहभागी व्हायचं आहे, जास्तीत जास्त संख्येने उपस्थित व्हायचं आहे। आता जसं लोक येऊ लागलेत, आता आता जास्त होऊ लागले, अजून वाढत जाणार आहे। तरी सर्व सद्भक्तांनी याचा पूर्णपणे आपण लाभ घ्यायचा आहे। तर आपला नाव जो आहे श्री महेश स्वामी यांच्याकडे द्यायचं आहे। आणि उद्याच्या शिवरुद्राभिषेकासाठी कोणाला बसायचं असेल, ज्या दाम्पत्यांना, ज्या यजमानांना, त्यांनी आज रात्रीपर्यंत श्री महेश स्वामी यांच्याकडे नाव द्यायचं आहे। आणि आपण पूजाला बसून या महायज्ञ आणि महारुद्राभिषेकामध्ये आपला नाव द्यायचं आहे। हा महायज्ञ जो आहे भारत कल्याणार्थ, जनकल्याणार्थ आणि विश्वकल्याणार्थासाठी हा होम, याग, यज्ञ क्रिया आणि पूजा प्रारंभ आहे। तरी सर्व सद्भक्तांनी याचा महाप्रसाद जो आहे आपण घ्यायचा आहे आणि आपल्या नातेवाईक आणि मित्रमंडळींना सुद्धा सांगायचं आहे की हा होनाचा आणि शिवरुद्राभिषेकाचा आपण हा घ्यायचा, आनंद घ्यायचा आहे। जसं तुम्ही पुण्य कमवलेलं आहात तसं सुद्धा त्यांना पण कमवू द्या। आणि आज पूजेचा मंगळवारचा श्री यागाचा आम्ही येथेच विराम देतो। ओम शांती शांती शांती।